आइए देखते हैं सुक्ति सुधा का प्रथम भाग। इसे सरल भाषा में समझाने के लिए हमारे साथ हैं डॉक्टर नीरज चंद्र आर्य। सुरस सुबोधा विश्व मनोज्ञा ललिता हृदय रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना। नमो नमः, स्वागतमत्र भवतां सर्वेषां एनसीईआरटी पक्षतः अस्मिन् प्रत्यक्ष पाठ्यक्रमे। प्रिय छात्राः, भवन्तः जानन्ति यत् सीबीएसई एकादश श्रेण्यां प्रचलित व्यवस्थानुसारं भाष्वती पाठ्यपुस्तकस्य तृतीय पाठे सुक्ति सुधा इति विषयः वर्तते। महामतिना चाणक्येन विरचितस्य चाणक्यनीतेः पण्डितप्रवरेण नारायणेन विरचितस्य हितोपदेशः इत्यस्मात् ग्रन्थात् संगृहीतानां कतिपयानां श्लोकानां संग्रहः अत्र परिदृश्यन्ते। मानवजीवने सदाचारस्य महत्त्वं सर्वादौ अत्यावश्यकम्। विशृङ्खलितमानवसमाजस्य शृङ्खलारक्षार्थं मानवजीवनं च नीतिमयम् आदर्शमयं च कर्तुं संस्कृतसूक्तीनाम् आवश्यकता विद्यते। चाणक्य विदुर भर्तृहरि प्रभृतयः विद्वांसः मानवजीवने सदाचारस्य महत्त्वम् अनुभूय नीतिश्लोकानां रचनां कृतवन्तः। अत्र भवतां भाष्वतीपुस्तकेऽस्मिन् सुक्ति सुधा इति पद्यभागे आद्य त्रिषु श्लोकेषु कुत्र कस्मिन् स्थाने वा स्थातव्यं, कः मानवस्य परमं मित्रम्, अपि च गुणानाम् उपयोगिता विषयकी वर्णना उपलभ्यन्ते। नीतिश्लोकाः मानवजीवनं सुसंस्कृतं कर्तुम् अत्यन्तम् उपयोगिनः सन्ति, नास्ति अत्र विप्रतिपत्तिः। आगच्छन्तु तर्हि श्लोकान् पठामः, तेषु नीतिगङ्गासु च अवगाहनं कुर्मः। अत्र प्रथमश्लोकः, यस्मिन् देशे न सम्मानो न वृत्ति न च बान्धवाः न च विद्यागमः कश्चित् वासं तत्र न कारयेत्। किमस्य श्लोकस्य अर्थं भवितुमर्हति? यस्मिन् स्थाने सम्मानं नास्ति, गौरवं क्षुण्णं भवति, तत्र वृत्तौ बाधा जायते। यत्र मित्राणि न सन्ति, यत्र विद्यावान् न कोऽपि अस्ति, तस्मिन् स्थाने वासं न करणीयं, न स्थातव्यम् इति अर्थः। अस्मिन् श्लोके सन्धियुक्तं पदं, तत्र भवन्तः पश्यन्तु वृत्तिर्न इति एकं सन्धियुक्तं पदं वर्तते। वृत्तिर्न इत्यस्य सन्धिच्छेदं कुर्मः चेत् किं भवति? वृत्तिः युक्त न। तत्र पुनः कश्चित् इति पदमस्ति, कश्चित् कः, चित् इति सन्धिच्छेदः, अत्र विसर्गसन्धिः। पुनश्च विद्यागमः इत्यत्र समासः वर्तते, तर्हि कः समासः? विद्यायाः आगमः, विद्यागमः, अत्र षष्ठी तत्पुरुषसमासः। अस्य अर्थं किं भवितुमर्हति? विद्यायाः प्राप्ति। तथैव वृत्तिः इत्यस्य वृत् धातोः क्तीन् प्रत्यये अर्थं भवति जीविका इति, वृत् क्तीन्। आगच्छन्तु तर्हि द्वितीयश्लोकं पश्यामः। अस्मिन्नेव सत्रे द्वितीयश्लोके कविः निगदति, छात्राः यथा मया कथितं पूर्वं सुक्तिसुधायाः द्वितीये श्लोके यथार्थमित्रस्य स्वरूपविषये महामतिना चाणक्येन कथितम्, आतुरे व्यसने प्राप्ते दुर्भिक्षे शत्रुसङ्कटे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धव, अथवा तत्र भिन्नरूपेण अपि लिखितमस्ति। किं लिखितमस्ति? उत्सवे व्यसने चैव दुर्भिक्षे राष्ट्रविप्लवे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः। अस्य श्लोकस्य सामान्यमर्थं भवति, यः खलु विपदि विलासव्यसनकाले दुर्भिक्षकाले, इत्युक्ते यदा खाद्याभावः भवति सुखसमये, मे जिसे आप हिन्दी में बोलते हो, तो शत्रूणां सङ्कटं काले राजद्वारे श्मशानभूमौ च उपस्थितो भूत्वा यः समादरति मित्रस्य सुखेन सुखी दुःखेन समभागी च भवति स एव प्रकृतं मित्रं। किम् अवगतं वा?
अत्र सन्धियुक्तं पदं किं तत्र पश्यन्तु यत्तिष्ठति इति पदमस्ति यस्तिष्ठति यः तिष्ठति यः तिष्ठति इति सन्धियुक्तं पदं पुनः समासः अस्ति दुर्भिक्षे भिक्षायाः अभावः अत्र अव्ययीभावसमासः तथैव राजद्वारे इति पदमस्ति राज्ञः द्वारं तस्मिन् तत्र षष्ठी तत्पुरुषसमासः पुनः एकं पदं विद्यते किं तत् पदं श्मशाने श्मशाने इत्यत्र शवानां शयनं तस्मिन् श्मशाने अत्रापि षष्ठी तत्पुरुषसमासः किम् अवगतं वा सम्प्रति तृतीयश्लोकं पठामः सुक्तिसुधायाः तृतीयश्लोके कविः निगदति कोतिभारः समर्थानां किं दूरं व्यवसायिनां को विदेशः सविद्यानां कः परः प्रियवादिनाम् अतीव सुन्दरः श्लोकः वर्तते अस्य श्लोकस्य अर्थं किं भवितुमर्हति भवतां पुरतः अहं वदामि ध्यानेन शृण्वन्तु यः समर्थः तस्य कृते अतिभारः किमपि नास्ति व्यवसायिनां कृते दूरं स्थानं किमपि नास्ति यतः यावत् दूरं भवतु नाम ते गच्छन्ति स्ववस्तूनां विक्रयं च कुर्वन्ति कुर्वन्ति न वा तथैव यः विद्यावान् भवति तस्य कृते विदेशः इति किमपि नास्ति यतोहि विद्या बन्धुजनो विदेशगमनो विद्या परं दैवतं विद्या राजसु पूजिता न तु धनं विद्या विहीनो पशुः अतीव सुन्दर श्लोकः वर्तते तत्र कविः एवं निगदति यत् विद्या बन्धुजनो विदेशगमनो विद्या परं दैवतं विद्यावलेन वयं बन्धुबान्धवैः सह मित्रैः सह वयं सुखेन वासं कर्तुं शक्नुमः विद्या राजसु पूजिता न तु धनो विद्याविहीनो पशु इत्युक्ते विद्यावलेन एव सः सर्वत्र परिचितः पूजितो वा भवति तथैव ये खलु प्रियवचनं व्यवहरन्ति प्रियकथां वा कथयन्ति ते सर्वेषां प्रियाः भवन्ति तस्य अप्रियः न कोऽपि तिष्ठति किम् अवगतं वा अत्र सन्धियुक्तं पदं किं भवितुमर्हति कोतिभारः इत्यत्र कः अतिभारः इति पदद्वयस्य मेलनेन कोतिभार इति पदं निष्पन्नं भवति तथैव को अप्रियः कोप्रियः अत्र खण्डकार विद्यते कोप्रियः इत्युक्ते कः अप्रियः एवं सन्धियुक्तं पदम् अत्र द्वयं वर्तते अवगतं वा तथैव समासान्तपदानि अपि सन्ति समासान्तपदानि किं भवितुमर्हन्ति अस्मिन् विषये चर्चयिष्यामः सविद्यानाम् इति एकं पदं वर्तते सविद्यानाम् इत्युक्ते विद्यया सह तेषाम् इति सहार्थे बहुव्रीहि समासः तथैव प्रियवादिनां प्रियं वदन्ति जे तेषां प्रियवादिनां तत्र उपपद तत्पुरुषसमासः इति अवगतं वा सुक्तिसुधा भवन्तः शृण्वन्ति सुक्तिसुधां पठन्ति प्रत्यक्षपाठ्यक्रममाध्यमेन NCERT पक्षतः अयं कार्यक्रमः प्रचलति प्रेयांसः छात्रः इतः पूर्वं भवद्भिः त्रयाणां श्लोकानां सामान्यमर्थं सन्धिसमासादिव्याकरणविषयिकी सम्यक् ज्ञानं प्राप्तम् चतुर्थश्लोके एवमस्ति काचः काञ्चन संसर्गात् धत्ते मारकतिं द्युतिं तथा सतसन्निधानेन मूर्खो जाति प्रवीणताम् अहहः अतीव सुन्दरं श्लोकं वर्तते अत्र कथ्यते काचः काञ्चन संसर्गात् धत्ते मारकतिं द्युतिं किमस्य अर्थं भवितुमर्हति वस्तुतः खण्डान्वयदण्डान्वयभेदेन अर्थकरणं द्विविधं खण्डान्वये इत्युक्ते प्रत्येकानां पदानाम् अर्थं तथैव दण्डान्वये इत्युक्ते श्लोकानां सामान्यतः अर्थकरणम् इति अत्र अस्माभिः दण्डान्वयः अनुक्रियते सामान्यतः यावत् भवतां कृते आवश्यकं तावत् सन्धिसमासादिव्याकरणविभागं च स्पर्शं कुर्मः आगच्छन्तु तर्हि अस्य श्लोकस्य अर्थम् अवगच्छामः अस्मिन् संसारे पण्डिताः मूर्खाः वा सन्ति के मूर्खाः अस्मिन् प्रसङ्गे कथ्यते नास्तिको मूर्ख उच्यते
यः नास्तिकः स एव मूर्खः, यः शास्त्रविहीनः सोऽपि मूर्खः, यः अध्ययनविमुखः सोऽपि मूर्खः, यः पठितुं न इच्छति पठने इच्छा नास्ति सः मूर्खः भविष्यति न वा, परन्तु तादृशः मूर्खः अपि पण्डितः भवितुम् अर्हति। कथं? यथा सुवर्णेन सह काचः, श्लोकेस्मिन् काञ्चन शब्दः प्रयुक्तः। सुवर्णेन सह काचः संसर्गेण आगच्छति चेत् तस्य शोभा वर्धते, जाजुल्यमानः दृश्यते। तथैव साधु संसर्गेण पण्डितेन सह मिलित्वा वा मूर्खोऽपि प्रवीणताम् आवहति, पाण्डित्यम् अर्जयति इति अर्थः। तत्सन्निधानेन, अत्र सन्निजुक्तं पदं वर्तते, तत्सन्निधानेन, तत् सत् निधानेन इति सन्धिच्छेदं भवति। अत्र पुनः सत्सन्निधानेन इति समासान्तपदं वर्तते, सतां सन्निधानं तेन इति षष्ठीतत्पुरुषसमासः। भवद्भिः अवगतं वा? तर्हि छात्राः, अद्य भवद्भिः यद् ज्ञातं, येषां श्लोकानां मया अर्थः कृतः, तेभ्यः एव श्लोकेभ्यः प्रश्नद्वयं भवतां कृते। प्रश्नस्य उत्तरं दातुं भवन्तः सर्वे प्रस्तुताः। प्रथमतः वदन्तु, किं मित्रं, कः बन्धुः वा? किमस्य प्रश्नस्य उत्तरं भवितुमर्हति? यः सुखे दुःखे वा, श्मशानकाले इत्युक्ते श्मशानभूमौ यः मित्रेण सह समसुखी भवति, समदुःखी वा भवति, सः एव उत्तमः मित्रम्। पुनः छात्राः, द्वितीयप्रश्नः भवतां कृते, विद्यावान् जनानां कृते किं न असम्भवम्? अस्मिन् विषये कथयन्तु, अस्य प्रश्नस्य उत्तरं प्रयच्छन्तु। विद्यावान् जनानां कृते विदेशः विदेशः न भवति, यतोहि तेषां समीपे विद्या अस्ति। येषां समीपे विद्या अस्ति, ये विद्यावन्तः जनाः, तेषां कृते देशः विदेशः वा किमपि न भवति। अवगतम्? तर्हि एतावत् उक्त्वा अहमद्य विरमामि। पुनः सुक्तिसुधयः अवशिष्टान् श्लोकान् भवन्तः अग्रिमे भागे पठिष्यन्ति। धन्यवादः। आज आपने देखा संस्कृत कार्यक्रम सुक्ति सुधा का प्रथम भाग। अगले अध्याय में देखेंगे यह कार्यक्रम का द्वितीय भाग। आज के लिए विदाई दीजिए। नमस्कार।